सर्वे सप्ततीतावसुन्दर ऋग्वेदो यजुर्वेदो सामवेदो धर्मः देवताभ्यो नमः चिन्तां हिरण्मयीं लक्ष्मीं जातवेदो ममावहे अहं जातवेदो लक्ष्मीं परमकामिनीं यस्यां हिरण्यं विन्देयं तामस्संवृजानम् अश्वपूर्वामोक्षं हस्तिनाथप्रभोजिनीम् ॐ स्वस्ति श्रीमहालक्ष्मी हिरण्यं विन्देयं तामस्संवृजानम् अश्वपूर्वामोक्षं हस्तिनाथप्रभोजिनीम् ॐ स्वस्ति श्रीमहालक्ष्मीभ्यो नमः ॐ विकृच्छी महानित्याय नमः सर्वभूतहितप्रायै नमः दृष्टायै नमः विभूत्यै नमः सुरभ्ये नमः परमात्मिकायै नमः वाच्यै नमः पद्मालयायै नमः पद्मायै नमः सुच्यै नमः स्वाहायै नमः सदायै नमः सुधायै नमः धन्यायै नमः हिरण्मयी नमः लक्ष्मी नमः नित्यपुष्टाय नमः विभावरी नमः दिच्यै नमः दिच्यै नमः